गणनायकं गजमुखं मोरेश्वरं सिद्धिदं बल्लायो मुरुडं विनायकमहं चिन्तामनी सेवरं लेनादि गिरिजात्मकं सुवरदं विघ्नेश्वरं ओसलं ग्रामो राणसंस्थितं गणपति पूर्या सदा मङ्गलम् राजाभिः नयनी देखो निचिम् करी हि कन्या सगुणावरानुपवरा पवनासिमा देज आका विचार श्रीकृ स्यासि समर कुमने रूक्मि वडिलतासि कुसने पूर्या सदा मङ्गलम् गङ्गाति सरस्वती च यमुना गोदावरी नर्मदा कावेरी शरयू महे तनया चर्मन्वती वेदिका क्षिप्रा वेत्रवती महासुरनदी ख्यातागया गण्डकी पूर्णात् पूर्ण जले समुद्रसहिता रामो रा विजयते रामं रमे शम्भजे रामेना बिहता निशाचरसू रामाय तस्मै नमा, रामा नास्ति परायणं परतरम् रामस्य दासोऽस्म्य रामे शीतलय सदा भवतु मे पूर्या सदा मं कस्तूरी कस्तूरी ललाट पटले वक्षस्थले वरमौक्तिकं करतले वेणूकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितम् कण्ठे च भोक्तावली गोपात्री परिवेष्टितो विजयते पूर्या सदा मङ्गलम् लक्ष्मीको शुभपारिजातकसुरा धन्वरीश्चन्द्रमा गाव मधुधा सुरेश्वर गजो रम्भादि मुखो विषं शङ्खो शङ्खोमृतं शाम्बुधे रत्नानि चतुर्दशं प्रतिदिनं कुर्वन्तु मङ्गलम् आता वधसा घटिका संपूर्ण आली भरो भावे सी भजा गलबला कोणीनकारो करु चिन्ता मे कुलदेवतास हृदय एका शासि सावधता